ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदुनाल्गव अध्यायम् गुणत्रयविभागयोगम् नाल्गवश्लोकम् सर्वयोनिशुकान्तेयमूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्यो निरहम् बीजप्रदः पिता ఓ అర్జున సమస్త జీవులందు ఏ శరీరములు ఉద్భవించుచున్నవో వాటికి మూల ప్రకృతియే మాతృస్థానము నేను బీజము నట్టి తండ్రిని सर्वयोनिशुकौन्तेय मूर्तयः मूर्तयः सम्भवन्त्याः सम्भवन्त्याः मूर्तयः सम्भवन्त्याः मूर्तयः सम्भवन्त याः सर्वयोनिषु तेयमूर्तयः सम्भवन्ति याः सर्वयोनिशुकान् तेयमूर्तयः सम्भवन्ति याः तासाम् तासाम् ब्रह्म ब्रह्म महद्योनिः महद्योनिः तासां ब्रह्म महद्योनिः तासां ब्रह्म अहम् अहं बीजप्रदः बीजप्रदः पिता पिता अहं बीजप्रदः पिता अहं बीजप्रदः पिता ्रह्म महद्योनिरहं बीजप्रदः पिता तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिषु सर्वयोनिषु कौन्तेय कौन्तेय सर्वयोनिषु कौन्तेय सर्वयोनिशुकौन्तेय मूर्तयः मूर्तयः सम्भवन्त्याः सम्भवन्त्याः मूर्तयः सम्भवन्त्याः मूर्तयः सम्भवन्त याः सर्वयोनिशुकौ तेयमूर्तयः सम्भवन्ति याः सर्वयोनिशुकं तेयमूर्तयः सम्भवन्ति याः तासां तासां ब्रह्म ब्रह्म महद्योनिः महद्योनिः तासाम तासां ब्रह्म महद्योनिः तासां ब्रह्म महद्योनिः अहं अहं बीजप्रदः बीजप्रदः पिता पिता अहं बीजप्रदः पिता अहं बीजप्रदः पिता ्रह्म महद्यो निरहं बीजप्रदः पिता तासाम् ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिषु सर्वयोनिशुकौन्तेय मूर्तयः सम्भवन्त्याः मूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्योनिः तासाम् ब्रह्म महद्योनिः अहं बीजप्रदः पिता अहं बीजप्रदः पिता सर्वयोनिशुकान्तेय सर्वयोनिशुकान्तेय मूर्तयः सम्भवन्त्याः मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता अहं बीजप्रदः पिता सर्वयोनिषु सर्वयोनिशुकौन्तेय मूर्तयः सम्भवन्त्याः सर्वयोनिशुकौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहम् बीजप्रदः पिता सां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सर्वयो निशुकौन्तेय मूर्तयः सम्भवन्ति याः सर्वयो निशुकां मूर्तयः सम्भवन्ति याः तासां महद्योनिः अहं बीजप्रदः पिता तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सर्वयोनिशुकान्तेय मूर्तयः सम्भवन्त्याः तासां महद्योनिः अहं बीजप्रदः पिता सर्वयोनिशुकान्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म अहं बीजप्रदः पिता निशुकौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहम् बीजप्रदः पिता सर्वयोनिशुकौन्तेय मूर्तयः सम्भवन्ति याः साम् ब्रह्म महद्योनिः अहं बीजप्रदः पिता सर्वयोनिशुकां ते मूर्तयः सम्भवन्ति महद्यो निरहम् बीज प्रदः पिता तासां ब्रह्म महद्योनिरहम् बीज प्रदः पिता सर्वयोनिशुकौन्तेयमूर्तयः सम्भवन्त्याः सर्वयोनिशुकान्तेयमूर्तयः या सम्भवन्ति याः तासां निरहं पिता तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिषु यूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्यो निरहम् बीजप्रदः पिता तासाम् ब्रह्म सर्वयोनिशुकां तेयमूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिशुकान्ते यमूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिशुकां तेयमूर्तयः सम्भवन्ति याः महद्योनिरहं बीजप्रदः पिता सर्वयोनिषु कौन्तेयमूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता निशुकौन्ते यमूर्तयः सम्भवन्तः तासां ब्रह्म महद्यो निरहं बीजप्रदः पिता सर्वयोनिशुकां तेयमूर्तयः सम्भवन्ति याः ्रह्म महद्योनिरहम्बीजप्रदः पिता सर्वयोनिशुकौन्तेयमूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिशुकौन्तेयमूर्तयः तासाम् सर्वयोनिशुकौं तेयमूर्तयः सम्भवन्तयाः तासाम् ब्रह्म महद्यो निरहं बीजप्रदः पिता सर्वं श्रीकृष्णार्पणमस्तु